व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य तृतीयाध्यायस्य चतुर्थपादस्य व्याख्यानं चलति। अद्य कर्तरिकृत इति सूत्रस्य व्याख्यानं भवति। कर्तरिकृत इति सूत्रविषये काशिका ग्रन्थे कीदृशं प्रतिपादनमस्ति पूर्वं तावत् विचार्यते। काशिकाकारः कथयति यत् कृतसंज्ञकाः प्रत्ययाः कर्तरिकारके भवन्ति। ये भी कृतसंज्ञका नाम तिङ् भिन्नाः धातु इत्यधिकार विहिताः प्रत्ययाः कृतसंज्ञकाः भवन्ति। कृदुत्पत्तिवाक्यानाम् अयं शेषः कृदुत्पत्तिवाक्यानाम् अयं शेषः तत्र येषु अर्थनिर्देशः नास्ति तत्र कर्तरिकृत इति सूत्रेण इति कर्तरि इति पदम् उपतिष्ठते। अर्थाकांक्षत्वात् न हि व्युत्पन्नादि वाक्येषु साक्षात् अनिर्देशे स तेषां निराकांक्षत्वात् एवं रूपेण अत्र एते सर्वेऽपि प्रत्ययाः यत्र निर्देशः कश्चन नास्ति न पतति तत्र कर्तरि एते सर्वे कृतप्रत्ययाः भवन्ति इति एतस्य सूत्रस्य आशयः। तेन करोति इति कारकः, करोति इति कर्ता, नन्दयति इति नन्दनः, गृह्णाति इति ग्राही, पचति इति पचः। एते सर्वेपि ळबुल् त्रिच् ल्यू णिन् अच् एते प्रत्ययाः कर्तरि भवन्ति। इत्थम् एतस्य सूत्रस्य व्याख्यानं भगवता काशिकाकारेण अत्र व्याख्यातम्। एतस्मिन् विषये यद्यपि पदमञ्जरीकारः बहु व्याख्यातवान् किन्तु तद्व्याख्यानं कैयट ग्रन्थे वर्तते इति कृत्वा तस्य पृथक्तया विचारः न क्रियते। भाष्ये तावत् कर्तरिकृत इति सूत्रविषये सूत्रप्रयोजनविषये एव पूर्वं जिज्ञासा वर्तते। कीदृशी जिज्ञासा तत्रास्ति? किमर्थम् इदम् उच्यते? कर्तरिकृत इति सूत्रस्य किं प्रयोजनं, किमर्थम् एतत् सूत्रम् उपदिष्टं वर्तते इति अनेके प्रश्नाः भवन्ति एतस्मिन् विषये। तत्र वार्तिककारः वार्तिकं प्रस्तूय कथयति कर्तरिकृत वचनम् अनादेशे स्वार्थ विज्ञानात्। कर्तरिकृतः भवन्ति इत्युच्यते। किं कारणम् उच्यते? अनादेशे स्वार्थ विज्ञानात्। चेत् कश्चन आदेशः नास्ति तर्हि सर्वे प्रत्ययाः स्वार्थे भविष्यन्ति। ते स्वार्थे न भवन्तु कर्तरि भवन्तु इति कृत्वा अत्र एतत् सूत्रम् उक्तमस्ति। यतो हि अनिर्दिष्टार्थाः प्रत्ययाः स्वार्थे भवन्ति। येषां प्रत्ययानाम् अर्थनिर्देशः नास्ति इति एतस्मिन् अर्थे अयं प्रत्ययः भवतु तदा ते प्रत्ययाः स्वार्थे नाम प्रकृत्यर्थे भवन्ति। यथा गुप्तिदिभ्यः सन् यवादिभ्यः कन् एते सर्वेपि
तत्र प्रत्ययः गुप्तिकेभ्यः सन् इत्यनेन धातुविहितः प्रत्ययः उदाहृतः। यावादिभ्यः कन् तत्र तद्धित प्रत्ययः उदाहृतः। गुप्तिकेभ्यः केन यावादिभ्यः केन एवं रूपेण एवं इमे प्रत्ययाः कृतः स्वार्थे स्युः। एवं इमे प्रत्ययाः कृताः, कृता नाम कृत संज्ञकाः, स्वार्थे स्युः, स्वार्थे भवेयुः। अनिष्टा स्वार्था अनिष्टा प्रत्ययाः स्वार्थे भवन्ति इति नियमात् येन ते प्रत्ययाः स्वार्थे न भवन्तु कर्तरि भवन्तु एतदर्थं कर्तरि इति सूत्रं कृतं वर्तते। स्वार्थे मा भुवन् कर्तरि यथा स्युः एवमर्थम् इदं सूत्रम् उपदिश्यते उच्यते तत्कार्यविधानाय कथ्यते। भाष्यकारः एतस्य निराकरणं विदधाति। सः कथयति नैतदस्ति प्रयोजनं यमिच्छति स्वार्थे आह तं भावे घञ् भवति इति। अत्र भाष्यकारः किं करोति, सूत्रकारः किं करोति। भाष्यकारस्य यद्यपि तस्य व्याख्यानं विदधाति, सूत्रकारः यत्र यस्मिन् अर्थे इच्छति तद्रूपेण तस्य तथा निर्देशं विदधाति। यथा अत्र यदा प्रकृत्यर्थे प्रत्ययविधानं वाञ्छितं भवति तदा भावे घञ् एवं रूपेण भावित सूत्रस्य विषये कथयति। तर्हि प्रश्नः भवति भवतु नाम भावे भवतु कर्मणि तर्हि मा भुवन्, कर्मणि ते प्रत्ययाः न भवन्तु इति कृत्वा अत्र कर्तरि कृतं वर्तते। भाष्यकारः तस्य विषयेपि उत्तरं ददाति। कर्मण्यपि यम् इच्छति आह तं धः कर्मणि ष्टन्, अत्र धा धातोः कर्मणि ष्टन् प्रत्ययः भवति, धः कर्मणि ष्टन् इति पतति। ष्टन् एव कर्मणि नान्यः इति तत्र नियमः भवति। अत्र कर्मणः नियमात् प्रत्ययः न नियतः इति कारकान्तरेपि ष्टन् प्राप्नोति, अतः अत्र कर्मणि इति कथितं वर्तते। तो कर्मणि विधीयमानः तत्र कारकान्तरे न भवति। अथवा द्वितीयः नियमः करिष्यते कर्मणि एव ष्टन्, कर्मणि एव ष्टन् प्रत्यय अन्यत्र न भवति। एवं रूपेण एतस्य व्याख्यानं कैयट प्रवृत्तिः कृतं वर्तते। अग्रे तावत् भाष्यकारः विचारं प्रस्तौति। भवतु नाम कर्मणि दोषः नास्ति, करणाधिकरणयोस्तर्हि मा भुवन् कर्णे अधिकरणे च न भवेत्, अधिकरणे प्राप्नोति। एवं करणाधिकरणयोस्तर्हि मा भुवन् कर्णे अधिकरणे च यत्र प्रत्ययः तत्र न भवेत् कर्तरि एव स्यात्। उच्यते कर्णाधिकरणयोरपि यमिच्छाः तम ल्युट् कर्णाधिकरणयोर्भवति। कर्णाधिकरणयोसिति लुट् प्रत्ययस्य विधानं तत्र विधात् एवं नास्ति, तत्र विधानं वाञ्छितं नास्ति। यत्र वाञ्छितं तत्र तथा कल्पयति सूत्रकारः। अग्रे तत्र प्रश्नः भवति भवतु न कर्ण अधिकरण विषये तत्र किमपि सूत्रं वर्तते यत् तत्र प्रत्ययाधिकार्यं करोति, किन्तु संप्रदानापादान विषये किमस्ति तदर्थमेतत् करणीयम्। उच्यते संप्रदान अपादान विषयेपि चिन्तनमस्ति। किमस्ति? संप्रदानापदो तर्हि मा भुवन्, संप्रदाने अपादाने च ते प्रत्ययः न भवन्तु इति कृत्वा तत्र कर्तरि कृत् इति कृतं वर्तते। भाष्यकारः तत्र प्रतिपादयति संप्रदानापादानयोरपि यमिच्छतं करोति। यथा दाशगोघ्नौ संप्रदाने, अत्र संप्रदान विषय प्रत्यय कथितः। भीमादयोपादाने, अत्र अपादान विषय प्रत्यय कथितः। तो य इदानीम अतोन्यः प्रत्ययः शेषः स अंतर्निवचनं कर्तरि भविष्यति। फलतः यह
तत्र अन्यः प्रत्ययः शेषः सः अंतरेण वचनं कर्तरि भविष्यति। तदर्थम अत्र कर्तृकृत सूत्रं कृतं वर्तते। अत्र उच्यते तदेव तर्हि प्रयोजनं स्वार्थे मा भूव। तदेव अर्थात तत्र कर्तरि विधानमेव एतत् सूत्रस्य प्रयोजनं वर्तते। स्वार्थे अर्थात भावे तेन भवन्ति इति रूपे तत्र इतरवारणं भवति। अत्र पुनः अपि शंकते भाष्यकारः ननु चोक्तं स्वार्थे इयम् इच्छति आह तं भावे घ भवति। स्वार्थे इयम् इच्छति आह तं भावे घय भवति इति कथयति। भावे घय इति सूत्रविषये तत्र कथितम्। उच्यते अत्र भावोऽपि द्विविधः वर्तते। कः पुनः एतयोः भावयोः विशेषः? एवयोः अनयोः भावयोः अर्थात प्रकृत्यर्थरूपः यः भावः, भावी सूत्रेण उक्तः यः भावः, अनयोः भावयोः कः भेदः, कश्च विशेषः इति विषये प्रश्नः। भाष्यकारः कथयति उक्तः भावभेदः भाष्ये। भावभेदः भाष्ये कस्मिन् भाष्ये? सार्वधातुके यक् इति सूत्रस्य भाष्ये तत्र भेदः कथितः। एकः भावः बाह्यः, अपरः भावः आभ्यन्तरः। अत्र उभयोः भावयोः भेदः वर्तते। आभ्यन्तरभेदः यः स आभ्यन्तरम् अर्थं कथयति। भावकः भावरूपः यः भेदः सः भावम् अर्थं कथयति। एव रूपेण उभयोः भावयोः भेदः वर्तते। अब तत्र एकः बाह्य भेदः, एकः बाह्य, अपरः आन्तरिकः। उभयोः भावयोः अत्र भेदः भवति भाभ्यन्तरयोत्वेन। एवं रूपेण अत्र शंका कृता। अतः अत्र एतस्मिन् विषये तत्र नागेशभट्टः किञ्चित् भिन्नतया व्याख्याति। तत्र नागेशभट्टः कथयति तत्र ननु आभ्यन्तरेऽपि भावे न भविष्यन्ति। एते प्रत्ययाः अभ्यन्तर भावेऽपि न भविष्यन्ति। किमर्थं? तुमर्थे सेन सेन इति तुमर्थ ग्रहणेन आभ्यन्तरे भावे क्षयादीनां नियमात् इति चेत् न इत्थं न कल्पनीयम्। कथं? सति हि तस्मिन् तत्र तुमर्थ ग्रहणेन भावग्रहणम्। अर्थात तस्मिन् सत्येव तुमर्थ पदेन भावग्रहणं भवति। असति तस्मिन् विधित्व संपत्तेः तुमर्थ ग्रहणं कर्तुरेव ग्रहणे स्यात्। तुमनर्थोऽपि उक्त न्यायेन कर्मणि एव सुरक्षितः स्यात्। अन्यथा तत्र एव न करणीयम्। तो इत्थमत्र भावभेद विषयेऽपि अत्र चिन्तनं विहितं वर्तते। तुमर आभ्यन्तरे भावे क्षयादिनमिति चेन्न तथा सति हि तस्मिन् तुमर्थ ग्रहणेन भावग्रहणम् असत् तस्मिन् विधित्व संपते तुमर्थ ग्रहणेन कर्तुरेव ग्रहणं स्यात्। तुमनोऽपि उक्ते न्यायेन कर्तरि एव प्रसक्ते इत्याशयः इति कथनस्य तात्पर्यं वर्तते। न कर्म च भाय चाकर्म इति भावग्रहणे तु न नियमः शक्यः विज्ञातुम् अकर्मकेभ्यः इति विशेषणाय तत् आवश्यकत्वात्। एवं रूपेण एतस्य विषये समाधानमत्र दत्तं वर्तते। प्रश्नः भवति भाष्यदृष्ट्या अस्ति प्रयोजनमेतत् यद्भवतः एतत् प्रयोजनम् उक्तं वर्तते तर्हि तस्य प्रयोजनम् अस्ति वा? भाष्यकारः किं तर्हि अर्थात् अवश्यमेव तत् प्रयोजनम् अस्ति। किं तर्हि इति तत्विषयं विषये तत्र ख्युनादि प्रतिषेधः नानावाक्यत्वात्। अत्र तत्र ख्युनादि प्रतिषेधः नानावाक्यत्वात्। तत्र ख्युनादीनां प्रतिषेधो वक्तव्यः। खुनादयः कर्तरि मा भूवन्। ख्युनादः कर्तन्य भवन्तु भावे भवन्तु एतदर्थम् अत्र चिन्तनमस्ति। एतस्य ख्युनादयः कर्तरि भवन्ति मा भुवन् इति विषये नागेशभट्टः एतस्य तात्पर्यं भाष्य तात्पर्यं वक्ति। अयं भावः
स्वस्वविषयकैः विहितानां प्रत्ययानां पश्चात् अनेन अर्थादेशनम् इति पक्षे यथा त्रिजादीनाम् अर्थः आदेश्यते एवं ख्युनादीनाम् अपि अति निर्दिश्ये ख्युनादीनामपि मप्यति दिश्येत अविशेषात् अर्थात तत्रापि देशस्य अधिकरण अत्र एतस्मिन् विषये उच्यते यथा त्रिजादीनाम् अर्थः आदिश्यते एवं ख्युनादीनामपि अति दिश्येत अतश्च अविशेषात् ततश्च तेषु विधानेन कर्तरि स्युः एवमेव अत्र कथं भवति इति विषये तत्र उच्यते ननु च करणे खुनादो विधीयन्ते तेन कर्तरि न भविष्यन्ति भवता उक्तं यत् खुनादीनां प्रतिषेधाय एतत् करणीयमस्ति किन्तु खुनादि प्रत्ययाः करणे भवन्ति करणे ख्युन् प्रयोगः तत्र वर्तते वाक्यम् अतः कर्तरि तेन भविष्यन्ति फलतः तद्वारणाय कथम् इत्थम् उच्यते कर्तरि इति सूत्रम् तस्य विषये अग्रे भाष्यकारः कथयति तेन च करणेषु स्युः अनेन च कर्तरि यदा उभयो विधानं स्यात् तर्हि किं स्यात् पर्यायापत्तिः स्यात् कदाचित् करणे स्युः तेन सूत्रेण अर्थात् करणे ख्युन् इति सूत्रेण कदाचित् अनेन स्युः अग्रे तावत् उच्यते ननु च करणे ख्युनादिभिः तेन कर्तरि न भविष्यन्ति तेन च करणेषु अनेन च कर्तरि एवं स्यात् भाष्यकारः तत्र कथयति तेन च करणे करणे ख्युन् इति सूत्रेण करणे स्युः अनेन अर्थात् कर्तरि कृत् इति सूत्रेण कर्तरि स्युः उभयत्रापि स्वरूपं वर्तते इति वक्तुं शक्यते प्रश्नः भवति ननु च अपवादत्वात् ख्युनादयो बाधकाः स्युः तो निरवकाशः विधि अपवादः तो निरवकाशस्य विधेः अपवादत्वात् ख्युनादिस्य करणादिः अर्थः विशेषविहितत्वात् कर्तुः बाधकः भविष्यति यदि करणे ख्युन् इति विशेषविहितः प्रत्ययः अपवादरूपः वर्तते सामान्य रूपेण कर्तरि कृत् या ख्युन् विधायकं सूत्रं करणे ख्युन् इति वर्तते तत् सामान्येन विहितस्य ख्युन् प्रत्ययस्य तत्र अबाधत्वात् बाधकः भविष्यति तत्र ख्युनादयो बाधकाः स्युः इति तत्र प्रतिपादितं भाष्यकारः तस्य समाधान विषये अग्रे तत्र वक्ति न स्युः किं कारणं नानावाक्यत्वात् नानावाक्येषु तत्र बाध्यबाधक भावना भवति समानवाक्ये भवति नानावाक्यं तच्चेदं च अर्थात् भिन्नं भिन्नं वाक्यं वर्तते भिन्नकाले उच्चरितं वर्तते समानवाक्यं नास्ति समाने वाक्ये च अपवादाय उत्सर्गाः बाध्यन्ते अर्थात् समाने वाक्ये इत्यस्य किं तात्पर्यं भवति समाने वाक्ये नाम समान कालिके वाक्ये समान विषय के वाक्ये भवति उत्सर्ग समान देशाः अपवादाः भवन्ति समान देशाः समान स्थल विषय एव तथा कल्प्यते यथा श्रीधन ईशः इत्यत्र यणः अपि प्राप्तिः वर्तते दीर्घस्य प्राप्तिः वर्तते समान स्थलं वर्तते समानोद्देश्यकम् एतद् वाक्यम् तत्र अबाधत्वात् यणं प्रबाध्य तत्र दीर्घः भवति तो समाने वाक्ये च अपबाधे उत्सर्गाः बाध्यन्ते इति नियमः किन्तु एतस्मिन् नियम विषये कथयति किं कथयति नानावाक्यत्वात् बाधनं न प्राप्नोति इदं यथा तत्र यतो हि बाध्यबाधक भावः यः वर्तते तत्र मुख्यतः लोक प्रमाणं वर्तते लोक प्रमाणेन तत्र अबाधोत्सर्ग अपवाद तत्र नियमः प्रवर्तितः वर्तते कथमिति चेत् यथा सर्वे ब्राह्मणो
दधिदीयताम् तक्रम कौंडिन्याय। तत्र कम कौंडिन्याय इति विषयः अत्र विशेषस्य विशेष विधानं वर्तते, किन्तु ब्राह्मणत्वेन तत्र कौंडिन्यस्यापि ग्रहणं वर्तते। तर्हि समानवाक्ये समानदेशे अत्र तक्रदानं दधिदानं बाधते, अतः अत्र कौंडिन्याय तक्रं दीयते दधि न दीयते एवं रूपेण तत्र विचारः कृतः वर्तते। तथैव यथा एकः प्रयोगः अस्माभिः उदाहृतः श्रीशः इति विषये, विष्णुदयः इति विषये। पूर्वं यणः प्राप्तिः भवति, अनन्तरं यदा ते तत्र किं भवति, अत्र स्वरूपं तत्र भिन्नम् आयाति। सर्वे ब्राह्मणो दधतीयां तक्रं कौंडिन्याय इत्यत्र अभिन्न कालत्वात् एकं वाक्यं विशिष्टस्य दानस्य प्रतिपादिकम्। विशिष्टस्य दानस्य दधिदानस्य तो तक्रेण दधि बाध्यते। तक्रं कौंडिन्याय इत्यत्र कौंडिन्योद्देशकं यत् दधिदानं तद्बाधितं भवति तक्रदानेन, तेन तक्रमेव लभते कौंडिन्येन न तु तावत् दधि लभ्यते। अतः अत्र किं स्यात्, यदा तु एवं रूपं सर्वं स्यात्, यतु कालभेदेन वाक्यद्वयम् उच्चार्यते। पूर्वाह्णे भोजन समये तत्र ब्राह्मणेभ्यो दधि दीयताम्, अनन्तरम् अपराह्णे तक्रं दीयताम्। तर्हि अत्र भिन्नकालत्वात् अत्र तक्रदाने दधिदानस्य बाधा न भवति। तदेव शोभते तस्मिन् समये। एवं रूपेण अग्रे तावत् विचारः भवति। कैयटः विचारं करोति, यदा तु कालभेदेन वाक्यद्वयम् उच्चार्यते। पूर्वाह्णे ब्राह्मण भोजन प्रकरणे दधि दीयताम्, दधि ब्राह्मणेभ्यो दीयताम्, अपराह्णे तक्रं कौंडिन्याय दीयताम्, तदा तक्रेण न दधि बाध्यते। तदा तक्रदाने दधिदानस्य बाधा न भवति। तथा यहापि कालभेदेन वाक्यद्वयोच्चारणात् अत्र बाध्यबाधक भावः नास्ति, अत्रापि तथा बोध्यम्। किन्तु यदा इत्थं नो तत्र नाङ्गीक्रियते, तो यथा यत्तु इगादिवाक्ये यद्येकं वाक्यं तच्च न तच्चेदं च ततः तच्छेषः। तो अत्र यत्तु इगादिवाक्ये यद्येकं वाक्यं तच्चेदं च ततः तच्छेषः। तच्छेषः भवति, तस्य विशेषः अत्र तस्य शेषः तच्छेषः, तस्य पूरकं भवति। अथ नानावाक्यं तदा अपवादः, नानावाक्यं तदा अपवादः भवति। तत्कथं भवति, असंभवाश्रयेण उभयो तत्र संभवस्वरूपं न भवति। यदांगस्य इति इगपेक्षा वचनावयवी संबंधे षष्ठी तदा स्थान षष्ठ्यभावात् अलोन्त्यस्य इत्यनुपस्थानं तदेव चाबाधत्वम् एवं रूपेण अत्र विचारः जायते। ख्युनादयस्तु कृत्वात् अनेन कर्तरिष्यः, अनेन कर्तरिकृत इति सूत्रस्य विधानेन कर्तरिष्यः करणादिश्रुत्या च करणादिषु अर्थेषु भवन्ति। तत्र अनेकार्थस्य युगपति अभिभवात् अत्र पर्यायः स्यात्। एवं अग्रे तत्र चिन्तनमस्ति। ख्युनादयस्तु कृत्वात् अनेन कर्तरिष्युः करणादिश्रुत्या च करणादिषु, अर्थात करणे खिन इत्यत्र करणेत्यस्य कथनात् तत्र करणे स्युः, कर्तर्कृत इत्यत्र तु कर्तरि स्युः।
तो एवं यत्र अनेकस्य अर्थस्य युगपद विधान असंभवात् पर्यायः स्यात्। एक कालावच्छेदेन उभयो विधानं न भवतु भवितुमर्हति। अतएव अत्र यत् कर्तेऽपि स्यात् पश्चिमेऽपि स्यात् तथा न विधानं भवितुमर्हति। एवं रीत्या अग्रे तत्र विचारेण तत्र कैयटः कथयति तत्र अनेकस्य अर्थस्य कृत अभिधान असंभवात् पर्यायः स्यात्। युगपत् एक कालावच्छेदेन अभिधानासंभवात् कथनस्य तत्र संभव कथनं संभवं नास्ति, यतः पर्यायपत्तिः भविष्यति, एकदा अस्मिन् अर्थे एकदा तस्मिन् अर्थे। एवं रूपेण अत्र विचारः भवति। तत्र अग्रे वार्तिककारः वार्तिकं प्रस्तौति तदवच्च कृत्येष्वेव कारकरणम् एवञ्च कृत्येषु कृत्यप्रत्यय विषये एव कारः क्रियते। तयोरेव कृत्यक्त खलर्थः एव रूपेण भावे चाकर्मकेभ्यः एवं तत्र उच्यते। प्रश्नः भवति किं प्रयोजनं? तच्च भव्याद्यर्थं वर्तते। भव्यादिषु समावेशः सिद्धो भवति। भाव्यादिषु सिद्धो भवति। यथा अत्र उच्यते गेयः माणवकः साम्नाम्। अत्र माणवकः साम्नां गेयः, गेयानि माणवकेन सामानि। एवं अत्र कर्मणि प्रत्ययः भवति। अत्रापि तत्र विचारयन् कैयटः प्रतिपादयति योऽयमर्थः उक्तः तेन तुल्यम् एव कारकरणम्। यः अयम् अर्थः उक्तः तेन तुल्यमेव एव कारकरणं वर्तते। तद्यथा कृत्वात् कर्तरि कृत्यादयः प्राप्ताः एव कारेण कर्तरि अपकृष्यन्ते भावकर्मणोः एव यथासु इत्येवम् अर्थम् इत्यर्थः इति तत्र प्रतिपादितं कैयटेन। भावे चाकर्मकः इत्यनेन अधिकारसहितं वाक्यं दर्शयति, तथा अधिकारस्य स्वरूपं तत्र वर्तते। एवं अत्र विचारः वर्तते किं प्रयोजनम् एव कारेण अन्यत्र समावेश ज्ञापनेन किं प्रयोजनम् इति विषये अत्र एव कारेण अन्यत्र समावेश ज्ञापनेन किं प्रयोजनम् इति प्रश्नः। तस्य तत्र समाधानं तथा दत्तं वर्तते। भव्यज्ञादि सूत्रे वाग्रहणं न कर्तव्यं तदन्तरेणापि भव्यादयः कर्तरि भवन्ति इत्याशयेन अत्र समावेश ज्ञापनात् एव करणात् भावकर्मणि न बाधिष्येते, अर्थात् भावकर्मणि एव तत्र कृत्यक्त खलर्थ प्रत्ययानां विधानं जायते। एवं अत्र तत्र विचारः वर्तते। अग्रे तावत् तत्र वाक्यमस्ति ऋषिदेवतयोस्तु कृद्भिः समावेश वचनं ज्ञापकम् असमावेशस्य। ऋषिदेवतोः कृद्भिः यदा कर्तृचर्षिदेवतयोः, अत्र ऋषिदेवतयोः कथनं वर्तते यदयं पापं यदि अयं तत्र वचनं समावेश वचनम् अत्र समावेशस्य ज्ञापकं कर्तृ इति सति संवेदार्थं चकारंशात् तद् ज्ञाप्यति आचार्य न भवति समावेशः। तत्र आचार्य कथयति अत्र तत्र समावेशः न भवति। प्रश्नः भवति किमर्थं तर्हि कृत्येषु एव कारः क्रियते, कृत्यविषयः एव तयोरेव इत्यत्र एव कारः यदा क्रियते तस्य प्रयोजनं मुख्यं किम् अस्ति? उच्यते एव कारकरणं च स्वार्थे तच्च भाव्याद्यर्थम्। अत्र एव
कार्यकरणम च अर्थे द्रष्टव्यम तयोः अर्थात भाव कर्मण्योः कृत्याः अर्थात कृत्य संज्ञकाः प्रत्यया भवन्ति भव्यादीनां कर्तरि च भव्यादीनां कर्तरि भवन्ति। पुनः अत्र प्रश्नः भवति किं प्रयोजनम् एतस्य सूत्रस्य अन्य तो प्रयोजन सूत्रेण कथंचित् सिद्ध्यति संपूर्णस्य विषय तथा न वक्तुं शक्यते। अतएव अत्र प्रश्नः भवति यत ऋषिदेवतयोः कृतभिः समावेश वचनं ज्ञापकम् असमावेशस्य उच्यते नैतज ज्ञापकम्। कथं ज्ञापकं नास्ति? उपादय उत्सर्गाः बाध्यन्ते। वादशास्त्रेण उत्सर्गशास्त्रस्य संवादः भवति। एष एव न्यायः यदुतापवादैः उत्सर्गाः बाध्येरन् इति तत्र विचारः भवति। अग्रे तावत् उच्यते तत्र विषये कश्चन दोषः अस्ति। कः दोषः? सैव दोषः स्मार्यते ग्रन्थकारेण। ननु चोक्तं नानावाक्यात् बाधकं न प्राप्नोति। एवं ननु चोक्तं नानावाक्यत्वात् बाधनं न प्राप्तु नहि विदेशस्थम् इति कृत्वातो नामकरणं भवति। इत्थमत्र विचारः आयाति। अग्रे तावत् उच्यते यदयं तत्र अतएव एष यदुत अपवादः उत्सर्गाः बाध्येरन्। अवाद शास्त्रेण उत्सर्ग शास्त्र से बाधा भवति अनेन ज्ञातं भवति। अत्र कृदुत्पत्ति वाक्यानामेव अयं शेषः तथा च समानकालिकतया अर्थनिष्ठेषु चरितार्थस्य विशेषार्थ निर्देशेन बाधः अनेन उच्कुत्तः वर्तते। अग्रे तावत् तत्र भाष्यवाक्यं वर्तते ननु चोक्तं नानावाक्यात् तद्बाधनं न प्राप्तो न विदेशः सम्मपि कृत्वातो नानावाक्यं भवति। यदुक्तं नानावाक्यत्वात् बाधनं न प्राप्नोति न विदेशः सम्मिति कृत्वा अतो नानावाक्यं प्राप्नोति। एवं अग्रे तावत् विचारः भवति नानावाक्यात् बाधनं न प्राप्नोति न विदेशस्थम् इति कृत्वा नानावाक्यं भवति। विदेशस्थम् अपि न प्राप्नोति। विदेशस्थमपि सत् एकं वाक्यं भवति। विदेशस्थं नाम भिन्न देशस्थं। तद् यथा द्वितीय अध्याये लुक् उच्यते तस्य चतुर्थषष्ठयोः अलुक् अपवादः उच्यते। एवमपि दृश्यते। स्थानभेदादपि तत्र भवति। अतएव अत्र वार्तिककारः तथा प्रस्तौति अनेकाख्यातयोगेऽपि वाक्यं न्यायापवादयोः एकमेवेष्यते कैश्चित् भिन्न रूप उपाश्रितः। अग्रे तत्र उच्यते अग्रे तावत् उच्यते अनेकाख्यातयोगेऽपि वाक्यं न्यायापवादयोः। अनेक आख्यात तिङन्तस्य योगेऽपि वाक्यं नाना न्यायापवादयोः विषये यत् वाक्यं तत् एकमेव इष्यते। उत्सर्गाविषये एकमेव इष्यते। कैश्चित् भिन्न रूपमिव स्थितम्। कैश्चित् भिन्न रूपमेव यद्यपि तत्र भिन्नं नास्ति भिन्न रूपाणि नियमः प्रतिषेधश्च विशेषस्तथाशति। नियमः भवतु प्रतिषेधो वा भवति विशेषो भवति। एते सर्वेपि ये नियमादयः द्वितीयो लुगाख्यातः एव रूपेण तत्रापि अग्रे एव रूपेण कथितमस्ति।
नियम प्रसिद्ध विशेष तथा सती द्वितीयो यो लुगाख्यात तच्छेषम अलुकम विदु, अर्थात यह द्वितीय यह लुक कथिता वर्तते तच्छेषम अलुकम विदु, तच्छेषम तद्भिन्नतया अत्र विशेषस्त एव रूपेण तत्र विचारः दर्शितः कैयटेन एतस्मिन् विषये। अग्रे तत्र वार्तिक विषये यत् पूर्वं वार्तिकमस्ति एवकारकरणं च चार्थे तच्च भव्यताद्यर्थम् इति विषये वदति भाष्यकारः। यद्यप्युच्यते एवकारकरणं स च चार्थे इति कथं पुनरन्यः नामानि अस्यार्थे विद्यते, तत्र नामानि कथं पुनरन्त्यो नाम अन्यस्यार्थे विद्यते, कथं पुनः अन्यः नाम अन्यः नाम कथं स्यात् यदा अन्यार्थार्थे विद्यते, कथम एवकारश्चार्थे वर्तते, एवकार चार्थे कथं वर्तते, एवं रूपेण अत्र विकल्पः कल्पितः वर्तन्ते। कथम एवकारश्चार्थे वर्तते, स एष एवकारः स्वार्थे वर्तते, यह एवकारः स्वार्थे वर्तते स एव तत्र तेषां तत्र स्वरूपं स्तौति। किं प्रयोजनं वर्तते, ज्ञापनार्थं। तर्हि प्रश्नः भवति किं ज्ञाप्यते एतस्य प्रयोगेण, एतद् ज्ञाप्यते आचारः इतः उत्तरं समावेशो भवति, इतः उत्तरं समावेशो भवति, अन्यत्र न भवति। किमेतस्य ज्ञापने प्रयोजनं, ज्ञापने किं प्रयोजनं वर्तते, तच्चोक्ते तच्च भव्याद्यर्थम्, सर्वं भव्य विधानाय ज्ञाप्यते। एवं एतस्य अग्रे तत्र विचारः भवति यत् किमेतस्य तच्च भव्याद्यर्थम्, भव्यादि समावेशः सिन्धो भवति, भव्य इत्येषां तत्र यथा गेयः माणवकः साम्नां गेयेन माणवकनेन गेयानि माणवकनेन और सामाय, एवं अत्र विचारः संजातः। अग्रे तत्र भाष्यकारः कथयति एतत् यदेतद् ज्ञाप्यते इहापि समावेशः प्राप्नोति दाशगोग्नौ संप्रदाने भीमादयोपादाने इति तस्य किं स्यात् स्वरूपम्, उच्यते अत्रापि सिद्धं भवति यदयम् आदिकर्मणि यक्तः कर्तरिचो इति शास्ति, तेन समावेशः तत्सिद्धः भवति। समावेशार्थं चकारं शास्ति, अत्र चकारस्य कथनं वर्तते तत् किमर्थं वर्तते, समावेशार्थं चकारं शास्ति, समावेशस्य कृते चकारशास्त्रम्। एवं रूपेण अत्र आदिकर्मणि तः कर्तरि सिद्धे समावेशे समावेशार्थं चकारं शास्ति, तज्ज्ञापिति आचार्य प्राग अम उतः समावेशो भवति। इत्थम् अग्रे तत्र विचारयन् भाष्यकारः कथयति किं पुनः अयं प्रत्यय नियमः धातोः परः अपकर्षक स्त्री प्रत्ययस्य, एवं रूपेण अत्र विचारः आयाति। अतएव अत्र पुनः विचारः जायते किं पुनः अयं प्रत्यय नियमः धातोः परः अकारः अक शब्दो वा नियोगतः कर्तारं ब्रुवन् कृतसंज्ञश्च प्रत्ययसंगश्च, एवं प्रत्यय नियमः धातो भवतु धातोः परः अकारः, अकार नाम अक शब्दो वा नियोगतः कर्तरि ब्रुवन् कर्तारं ब्रुवन् कर्तर्थं कथयन् कृतसंज्ञः प्रत्ययसंज्ञश्च भवति, एवं रूपेण अत्र कल्प्यते। यतो हि सिद्धे शब्दार्थ संबंधे तत्र तथा कृतं वर्तते। प्रत्यय नियमः कीदृश, धातोः परः कृत्य प्रत्ययः कर्तरि वर्तताम्, अर्थात् कर्तृलक्षणेऽर्थे कृत् प्रत्ययो नियम्यते। नियोगतः इत्यस्य किं तात्पर्यम्, कर्तरि कृत् इत्यस्मात् आचार्य नियोगात्
आदेशात् इत्यर्थं क्रियते। एवं कार्यशब्दाभ्युगे चास्य पक्षस्य संभवः भवति। अग्रे तत्र भाष्य पंक्तिरस्ति आहोषित संज्ञा नियमो धातोः परः अकारः अक्षब्दो वा स्वभावतः कर्तारम्भूर्वन् कृतसंज्ञश्च भवति प्रत्ययसंज्ञश्च। अर्थात संज्ञा नियमः करणीयः। कीदृशः संज्ञा नियमः स्यात्? धातोः परः अकारः, धातोः परः अकारो वा भवतु अक्षब्दो वा भवतु स्वभावतः कर्तारम्भूर्वन्, स्वभावतः यतो तस्मिन् अर्थस्य विधानात् कर्तृब्रुवन् कृतसंज्ञश्च भवति तस्य प्रत्ययसंज्ञा भवति। प्रश्न भवति एतस्मिन् विषयभूते विचारे तत्र अतिरिक्तः किं भवति? सर्वं कार्यं तु प्रवर्तते एव। उच्यते नित्यशब्दार्थ सम्बन्धाभ्युपगमात्। नित्यशब्दार्थ सम्बन्ध एतस्य अभ्युपगमन विषये अयं पक्षः अत्र चरितार्थः भवति। नित्य शब्दार्थ संबंधाभ्युपगमन निबंधेर्थे तो एवं रूपेण अत्र यथा विचारः कथयति यत् अत्र प्रत्ययनियमः संज्ञानियमो वा। तत्र प्रत्ययनियमः विषय पूर्वं कथितः यद् धातोः परः अकारः शब्दो वा नियोगतः कर्तारं ब्रुवन् कृतसंज्ञश्च प्रत्ययसंज्ञश्च भवति। यदा तत्र संज्ञानियमः क्रियते तदा धातोः परः अकारः शब्दो वा स्वभावतः कर्तारं ब्रुवन् कृतसंज्ञश्च भवति प्रत्ययसंज्ञश्च। कृत्यसंज्ञामपि लभते प्रत्ययसंज्ञामपि लभते। तत्र अग्रे उच्यते तावत् कश्चात्र विशेषः पूर्वं प्रश्नः भवति। अत्र कः विशेषः? तस्मिन् विषये उच्यते तत्र प्रत्ययनियमे अनिष्टः प्रसंगः। अत्र प्रत्ययनियमः क्रियते तर्हि अनिष्टः प्रसंगः। कः अनिष्टः भवति? तत्र प्रत्ययनियमे सति अनिष्टं प्राप्नोति काष्ठाभिदब्राह्मणः बलभिदब्राह्मणः एषोपनियोगतः कर्तारं संज्ञस्य स्यात् प्रत्ययसंज्ञश्च। अत्रापि तथैव स्यात्। तो यत्र प्रत्ययनियमः वर्तते काष्ठभिद् ब्राह्मणः, काष्ठं भिन्नति काष्ठभिद् ब्राह्मणः बलभिद् ब्राह्मणः। तो अत्र प्रत्ययनियमः एषोऽपि नियोक्तः कर्तारं संज्ञस्य स्यात् प्रत्ययसंज्ञश्च। अत्रापि दोषः दत्तः वर्तते। उच्यते संज्ञानियमे सिद्धम्। संज्ञानियमे अत्र सिद्धं भवति। संज्ञानियमे सद् सिद्धं भवति। नहि अत्र अकारः लौकिकः प्रयोगे कर्तरि ब्रवीति प्रषेधवाचित्वात् कृतसंज्ञ प्रत्ययोः अत्र अप्रवृत्ति वर्तते। अग्रे तावत् उच्यते संज्ञानियमे सिद्धं। संज्ञानियमे सिद्धं भवति। संज्ञानियमे सति सिद्धं भवति। संज्ञानियमः कः कीदृशः वर्तते? यद्यपि तस्य विषये पूर्वमुक्तमासीत्। नहि अत्र अकारः लौके प्रयोगे कर्तारं ब्रवीति प्रतिषेधवाचित्वं कृतसंज्ञ कृत प्रत्यय संज्ञयोः अप्रवृत्तिरित्यर्थः। अत्रापि तत्र दोषः दीयते। यदि संज्ञानियमः विभक्तादिषु दोषः। संज्ञानियमः चेत् विभक्तादिषु विभक्ताः भ्रातरः पीताः गावः इति न सिद्ध्यति। प्रत्ययनियमे सिद्धति पुनः परिगणिताभ्यः प्रकृतिभ्यः परः तनियोगतः कर्तारं कथयति। एवं न च इमाः तत्र परिगण्यते प्रकृतयः न परिगण्यते अतः तत्रापि न कश्चन दोषः अने तथा वक्तुं शक्यते। विभक्ताः भ्रातराः पीताः गावः इति नत्र न सिद्ध्यति। प्रत्ययनियमे पुनः सति परिगणिताभ्यः प्रकृतिभ्यः परः प्रत्ययनियोगतः कर्तारम् आह न चेमाः तत्र परिगण्यन्ते प्रकृतयः तत्र न भविष्यति इति प्रश्नः। समाधान विषय अत्र उच्यते विभक्तादिषु चाप्राप्तिः प्रकृते प्रत्यय परवचनात्। संज्ञा नियम विषय अत्र प्रतिपादयति। विभक्तादिश्च प्रत्ययनियमस्य अप्राप्तिः। विभक्तादि विषये प्रत्ययनियमस्य तत्र प्राप्तिर्नास्ति। किं कारणं? प्रकृतेः प्रत्यय परवचनात्। यतो हि प्रकृतेः परः प्रत्ययः भवति।
तत्र सूत्रम एवं अस्ति प्रत्ययः परश्च एवं रूपेण प्रकृते प्रत्यय प्रवचनात् परिगणिताभ्यः प्रकृतिभ्यः परक्तः स्वभावतः कर्तारमात् परिगणितः धातुभ्यः प्रकृतिभ्यः एव विहितः सवक्ता प्रत्ययः प्रकृतिभ्यः परः स्वभावतः कर्तृर्थं कथयति न चेमाः तत्र परिगण्यन्ते एतेषां तत्र परिगणन विनाशतः तत्र एवं भूतः कश्चन दोषः अपतति। एवं अग्रे तत्र उच्यते न तर्हि इदानीम् अयं साधुर्भवति इदानीम् अयं साधुर्न भवति भवति साधुर् न तु कर्तरि साधु तो भवति किन्तु कर्तरि न भवति कथं तर्हि कर्तृत्वं गम्यते अत्र कर्तृत्वं कथं गम्यते उच्यते अकारः मत्वर्थीयः अत्र अकारः मत्वर्थः आ अस्ति अस्य इति अ विभक्तम एषाम् अस्ति इति विभक्ताः पीताम् एषाम् अस्ति इति गीता तो एवं रूपेण अत्र अग्रे विचार अकारो मत्वर्थीयः विभक्तम एषाम् अस्ति इति विभक्ताः पीतम एषाम् अस्ति इति पीता तो पीतम एषाम् अस्ति इति पीता इति रूपेण भवति अथवा उत्तरकालः लोपः अत्र द्रष्टव्यः विभक्ति तत्र उच्यते अथवा उत्तरपद लोपो अत्र द्रष्टव्यः विभक्त धना विभक्ता पंडिता एवमेव अग्रेपि तथैव वर्तते सर्वत्रापि तथा विचारः करणीयः तो इत्थम् अग्रे तत्र समाधानं वक्ति भाष्यकार अथवा उत्तरपदलोपः अत्र द्रष्टव्यः विभक्तधनाः अथवा उत्तरपदलोपः अत्र द्रष्टव्यः विभक्तधनाः विभक्ताः विभक्तधनाः विभक्ताः पीतोदकाः पीता एवं रूपेण करणीयम् इत्थम् अत्र विचारः सञ्जातः तस्मिन् विषये कैयटः कथयति विभक्तम् इति विभक्तं धनम् इति पीतम् उदकम् इति विभक्तधनाः विभक्ताः विभक्तं धनम् येषां ते विभक्तधनाः विभक्ताः आकृति गणस्य अर्षादि कथं तत्र अप्रत्यय भवति अत्र आकृति गणया अत्र आकृति गणेन आकृत्या गणयति इति आकृति गण तो अर्षादिभ्यो अच इति सूत्रेण अत्र अच प्रत्यय भवति अथवा गम्यमानस्य अर्थ शब्दस्य अप्रयोगः एव लोपः अत्र विमतः यत्र गम्यमानस्य अर्थस्य शब्दस्य गम्यमानार्थस्य शब्दस्य गम्यमानार्थबोधकः यः शब्दः तस्य अप्रयोगः एव लोकः अभिलोके अभिमतः लोपः अभिमतः इत्यस्य वर्तते विभक्ता भ्रातर इत्यत्र च धनस्य यद् विभक्तत्वं तद् भ्रातृगण भ्रातृषु उपचर्यते पीता गाव इत्यत्र उदकस्य पीतत्वं गोषु आरोप्यते इत्थम् अत्र विचारः सञ्जातः अग्रे सूत्रं वर्तते लः कर्मणि चाक्रमकेभ्यः एतस्य सूत्रस्य केवलं काशिका ग्रन्थदृशा अत्र विचारः भवति अग्रे तत्र भाष्यदृशा विचारः करिष्यामः अत्र अयं काशिकाकारः एतस्य विषये प्रतिपादयति लह इति उत्सृष्टानुबन्धं सामान्यं गृह्यते उत्सृष्टानुबन्धम् अर्थात तत्र यत्र न केऽपि अनुबन्धात्र वर्तन्ते तादृशं सामान्य ल इति स्वरूपम् अत्र गृहीतं वर्तते लह इति प्रथमा बहुवचनान्तम् एतत् पदमस्ति लकाराः कर्मणि कारके भवन्ति चकारात् कर्तरि भवन्ति अकर्मकेभ्यः धातुभ्यः भावे भवन्ति पुनः चकारात् कर्तरि भवन्ति इति एतत् सूत्रस्य अर्थः गम्यते ग्रामो देवदत्तेन अत्र कर्मणि लकारः गच्छति ग्रामं देवदत्तः अत्र कर्तरि लकारः आस्यते देवदत्तेन इति अकर्मकेभ्यः अत्र भावे लकारः आस्ते देवदत्तः इत्यत्र कर्तरि लकारः सकर्मकेभ्यः भावे न भवन्ति इत्येवं रूपेण एतस्य चिन्तनं
काशिकाकारेण सूत्रस्य विहितमस्ति। भाष्येऽपि तावत् अत्र एतस्य सूत्र विषये एव चिन्तनमस्ति, किन्तु अत्र यतो हि समय अधिकः सञ्जातः इति कृत्वा अत्र विरम्यते। श्वस्तने एतस्य विषये वयं विचारं कर्ता स्मः। अद्य अत्र विरम्यते। सर्वेभ्यो नमः।